ओम श्री गणेशाय नमः। ओम श्री गुरुवे नमः। ओम नमः शिवाय। श्री अनाहतेश्वर सम्मोहन कवचम। श्री ईश्वर सम्मोहन कवचम। अथ त्रिषष्टितमः पटलः। श्री आनंद भैरवी उवाच। कवचं शृणु चास्यैव लोकनाथ शिवापते। ईश्वरस्य परं ब्रह्म निर्वाण योगदायकं। कवचं दुर्लभं लोके नाम सम्मोहनं परं। कवचं ध्यानमात्रेण निर्वाण फल भाग भवेत्। अस्य किं त्वत्र महात्म्यम्। अस्य पुत्वत्र महात्म्यं। तथापि तद् वदाम्यहं केवलं ग्रन्थिभेदाय निजदेहानुरक्षणात्। सर्वेषामपि योगेन्द्र देवानां योगिनां तथा भावादिसिद्धिलाभाय काय निर्मलसिद्धये। प्रकाशितं महाकाल तव स्नेहवशादपि। सर्वे मंत्राः प्रसिद्ध्यन्ति सम्मोह कवचाश्रयाः। कवचस्य ऋषिर्ब्रह्मा छन्दो अनुष्टुभ उदाहृतम्। ईश्वरो देवता प्रोक्तस्तथा शक्तिश्च काकिनी। कीलकं क्रूं तथा ज्ञेयं ध्यान साधन सिद्धये। हृदब्ज भेदनार्थे तु विनियोगः प्रकीर्तितः। विनियोगः एतत् श्री सम्मोहन महाकवचस्य ब्रह्मा ऋषिरनुष्टुप् छन्दः। ईश्वरो देवता काकिनी शक्तिः क्रूं कीलकं ध्यान साधन सिद्धये। हृदब्ज भेदनार्थे जपे विनियोगः। कवचं प्रणवो मे पातु शीर्षं ललाटं च सदा शिवः। प्रासादो हृदयं पातु बाहुयुग्मं महेश्वरः। पृष्ठं पातु महादेव उदरं कामनाशनः। पार्श्वौ पातु कामराजो बालः पृष्ठतलान्तरं। कुक्षिमूलं महावीरो ललितापतिरीश्वरः। मृत्युञ्जयो नीलकण्ठो लिङ्गदेशं सदावतु। लिङ्गाधो मुद्रिका पातु पादयुग्मम् उमापतिः। अङ्गुष्ठं पातु सततं पार्वती प्राणवल्लभः। गुल्फं पातु त्र्यम्बकश्च जानुनी युवतीपतिः। उरुमूलं सदा पातु मञ्जुघोषः सनातनः। सिमनी देशमा पातु भैरवः क्रोधभैरवः। लिङ्गदेशोद्गमं पातु लिङ्गरूपी जगत्पतिः। हृदयाग्रं सदा पातु महेशः काकनीश्वरः। ग्रीवां पातु वृषस्थश्च कण्ठदेशं दिगम्बरः। लम्बिकां पातु गणपो नासिकां भवनाशकः। भ्रूमध्यं पातु योगीन्द्रः महेशः पातु मस्तकं। मूर्धनि देशं मुनीन्द्रश्च द्वादशस्थो महेश्वरः। मूर्धनि देशं मुनीन्द्रश्च द्वादशस्थो महेश्वरः। द्वादशाम्भोरुहं पातु काकिनी प्राणवल्लभः। नाभिमूलाम्बुजं पातु महारुद्रो जगन्मयः। स्वाधिष्ठानाम्बुजं पातु सदा हरिहरात्मकः। मूलपद्मं सदा पातु ब्रह्मेन्द्रो डाकिनीश्वरः। कुण्डलीं सर्वदा पातु डाकिनी योगिनीश्वरः। कुण्डली मातृका पातु वटुकेशः शिरोहरः। राकिनी विग्रहं पातु वामदेवो महेश्वरः। पंचाननः सदा पातु लाकिनी वज्र विग्रहं।
स्वस्थानं द्वादशारं च वीरः पातु सुकाकिनीं वीरेन्द्रः कर्णिकां पातु द्वादशारं विशासनः षोडशारं सदा पातु क्रोधवीरः सदाशिवः मां पातु वज्रनाथेशो अरिभयात् क्रोधभैरवः षट्चक्रं सर्वदा पातु लाकिनी श्री सदाशिवः षोडशाम्भोरुहान्तस्थं पातु धूम्राक्षपालकः दिङ्गनाथेशो महाकायो मां पातु परमेश्वरः आकाशगङ्गाजटिलो द्विदलं पातु मे परं गंगाधरः सदा पातु हाकिनीं परमेश्वरः हाकिनी परशिवो मे भ्रूपद्मं परिरक्षतु दण्डपाणीश्वरः पातु मनोरूपं द्विपत्रकं साधुकेशः सदा पातु मनोन्मन्यादिवासिनम् पिङ्गाक्षेशः सदा पातु भयभूमौ तनुं मम उन्मनीयस्थानकं पातु रोधिनीसहितं मम सुधाघटः सदा पातु ममानन्दादिदेवताम् आनन्दभैरवः पातु गूढदेशाधिदेवतां मायामयोपहा पातु सुषुम्ना नाडिका कलाम् इडाकलाधरं पातु कोटिसूर्यप्रभाकरः पिङ्गलामिहिरं पातु चन्द्रशेखर ईश्वरः कोटिकालानलस्थानं सुषुम्नायां सदावतु सुधासमुद्रो मां पातु रत्नकोटिमणीश्वरः शिवनाथः सदा पातु कुण्डलीचक्रम् एव मे विष्णुचक्रं महादेवः कालरात्रः कुलान्वितं मृत्युजेता सदा पातु सहस्रारं सदा मम सहस्रदलगं शम्भुं स्वयंभूः पातु सर्वदा सर्वरूपिणम् ईशानं पातु शर्वो हि सर्वदा सर्वत्र सर्वदा पातु श्रीनीलकण्ठ ईश्वरः सर्वबीज स्वरूपो में बीजमालां सदावतु मातृकां सर्वबीजेशो मातृकारणं शिवो मम मातृकां सर्वबीजेशो मातृकारणं शिवो मम अहंकारं हरः पातु करमालां सदा मम जले अरण्ये महाभीतौ पर्वते शून्यमण्डपे व्याघ्र भल्लूक महिष पश्वादि भय दूषिते महारण्ये घोर युद्धे गगने भूतले तले अत्युत्कटे शस्त्र घाते शत्रु चौरादि भीतिषु महासिंह भये क्रूरे मत्त हस्ते भये तथा ग्रह व्याधि महाभीतौ सर्पभीतौ च सर्वदा पिशाच भूत वेताल ब्रह्म दैत्य भयादिषु अपवादापवादेषु मिथ्यावादेषु सर्वदा कराल कालिकानाथः प्रचण्डः प्रखरः परः उग्रः कपर्दिभिदंष्ट्री भीमदंष्ट्री कालाच्छन्नकरः कविः क्रोधाच्छन्नो महोन्मत्तो गरुडीशो महेशभृत् पञ्चाननः पञ्चरश्मिः पावनः पावमानकः शिखामात्रा महामुद्राधारकः क्रोधभूपतिः द्रावकः पूरकः पुष्टः पोषकः पारिभाषिकः ऐते पां तु महारुद्रा द्वाविंशति महाभये ऐते सर्वे शक्तियुक्ता मुण्डमाला विभूषिताः अहंकारेश्वराः क्रुद्धा योगिनस्तत्त्वचिन्तकाः चतुर्भुजा महावीराः खड्गखेटकधारकाः कपाल शंखमालाढ्या नानारत्नविभूषिताः किङ्किणीजालमालाढ्या हेमनूपुरराजिताः
नानालङ्कारशोभाढ्याश्चन्द्रचूडाविभूषिताः सदानन्दयुताः श्रीदा मोक्षदाः कर्मयोगिनां सर्वदा भगवान् पातु ईश्वरः पान्तु नित्यशः ब्रह्मा पातु मूलपद्मं श्रीविष्णुः पातु षड्दलं रुद्रः पातु दशदलम् ईश्वरः पात्वनाहतम् ईश्वरः पातु अनाहतं सदाशिवः पातु नित्यं षोडशारं सदा मम परो द्विदलमा पातु षट् शिवाः पान्तु नित्यशः अपराः पान्तु सततं मम देहं कुलेश्वराः पूर्णं ब्रह्म सदा पातु सर्वांगं सर्वदेवताः कालरूपी सदारूपी मनोरूपी शिरो मम आत्मलीनः सदा पातु ललाटं वेदवित्प्रभुः वाराणसीश्वरः पातु मम भ्रूमध्यपीठकं योगीनाथः सदा पातु मम दन्तावलिं दृढम् ओष्ठाधरौ सदा पातु झिल्टीशो भौतिकेश्वरः नासापुटद्वयं पातु भारभूतीशो अतिथीश्वरः गण्डयुग्मं सदा पातु स्थाणुकेशो हरेश्वरः कर्णदेशं सदा पातु अमरो अर्धीश्वरो मम महासेनेश्वरस्तुण्डं मम पातु निरन्तरं श्रीकण्ठादिमहारुद्राः स्वाङ्गग्रन्थिषु मातृकाः मां पातु कालरुद्रश्च सर्वाङ्गकालसंक्षयः अकालतारकः पातु उदरं परिपूरकः अगस्त्यादिमुनिश्रेष्ठाः पान्तु योगिन ईश्वराः श्रीनाथेश्वर ईशानः पातु मे सूक्ष्मनाडिकाः त्रिशूली पातु पूर्वस्यां दक्षिणे मृत्युनाशनः पश्चिमे वारुणीमत्तो महाकालः सदावतु उत्तरे चावधूतेशो भैरवः कालभैरवः ईशाने पातु शान्तिशो वायव्यां योगीवल्लभः मरुत्कोणे दैत्यहन्ता पातु मां सततं शिवः वह्निकोणे सदा पातु कालानलमुखाम्बुजः ऊर्ध्वं ब्रह्मा सदा पातु अधो अनन्तः सदावतु सर्वदेवः सदा पातु सर्वदेहगतं सुखम् इहारहा वल्लभः पातु कालाख्येशो गुणो मम रविनाथः सदा पातु हृदयं मानसं मम चन्द्रेशः पातु सततं भ्रूमध्यं मम कामदः वज्रदण्डधरः पातु रक्ताङ्गेशस्त्रिलोचनं बुधः श्यामसुन्दरेशः पातु मे हृदयस्थलं सुवर्णवर्णगुर्वीशो मम कण्ठं सदावतु सिन्दूरजलदच्छन्नाद्यर्कशुक्रेश्वरो गलं सिन्दूरजलदच्छन्नाद्यर्कशुक्रेश्वरो गलं नाभिदेशं सदा पातु शनिश्यामेश ईश्वरः राहुः पातु महावक्त्रः केवलं मुखमण्डलं केतुः पातु महाकायः सदा मे गुह्यदेशकम् इन्द्रादिदेवताः पान्तु परिवारगणैर्युताः शिरोमण्डलदिग्रूपं पान्तु वैकुण्ठवासिनः भैरवा भैरवीयुक्ताः सर्वदेहसमुद्भवाः भीमदंष्ट्रा महाकाया मम पान्तु निरन्तरम् यज्ञभुङ्गनीलकण्ठो मे हृदयं पातु सर्वदा उन्मत्तभैरवाः पान्तु ईश्वराः पान्तु सर्वदा क्रोधभूपतयः पान्तु श्रीमायामदनान्विताः क्रोधभूपतयः पान्तु श्रीमायामदनान्विताः फलश्रुतिकथनम्
इसके बाद फलश्रुति का भाग है। तो फलश्रुति का भाग और इस कवच से संबंधित कुछ शब्दों के अर्थ वीडियो के दूसरे भाग में रखे गए हैं। इस कवच को अच्छी तरह से, पूरी तरह से समझने के लिए वीडियो के दूसरे भाग को अवश्य ही देखें। धन्यवाद।